ॐ नमो भगवते गजाननाय। श्रीसूक्तम्। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह। ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं वृषानहम्। अश्वपूर्वां रथमध्यां हस्तिनादप्रमोदिनीं श्रियं देवीमुपहुये श्रीर्मा देवी जुगतां। कां सुस्मितां हिरण्यप्राकारामार्णां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहुये श्रियम्। चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवदृष्टानुदारां तां पद्मिनीं शरणं प्रपद्ये। अलक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव्यक्षोतबिल्बः तस्य फलानि तपसानुदन्तु। या अन्तराया शुभाया अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्रमणिना सह। प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमद्दिं ददातु मे। क्षुत्पिपासामलां ज्येष्ठां लक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां निर्णुन्मे विहात्। गन्धद्वारां दुराधर्षां नित्यपुष्टां करीष्णीं ईश्वरीं सर्वभूतानां तामिहोपहुये श्रियम्। मनसः काममापूर्तिं वाचः सत्यमसीमहि पशूनां रूपमन्यस्य मयि श्रीः यशः। कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासयन्निकुटे मातरं पद्ममालिनीम्। आपः सृजन्तु स्निग्धानि चिक्रीतभस्मे गृहे निजदेवीं मातरं श्रियं वासयन्निकुटे। आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह। आर्द्रां यःकरिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो आवह। ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योषां विन्देयं पुरुषानहम्। यः सुचिन्त्रयतो भूत्वा जुह्वादाज्यमन्वहम् सूक्तं पञ्चदशर्जं च श्रीकामः सततं जपेत्।